श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं चतुष्षष्टितमः सर्गः तदुक्तमतिकायस्य बलिनो वा बाहुशालिनः कुम्भकर्णस्य वचनं श्रुत्वोवाच महोदरः कुम्भकर्णकुले जातो दृष्टप्राकृतदर्शनः अवलिप्तो न शक्नोषि कृत्यं सर्वत्र वेदितुं न हि राजा न जानीते कुम्भकर्णनयानयौ त्वं तु कैशोरका दृष्टः केवलं वक्तुमिच्छसि स्थानं वृद्धिं च ध्यानिं च के देशकालविधानवे आत्मनश्च परेषां च बुध्यते राक्षसर्षभः यत्त्वशक्यं बलवता कर्तुं प्राकृतबुद्धिना अनुपासितवृद्धेन कः कुर्यात् तादृशं नरः यास्तु धर्मार्थकामांस्त्वं ब्रवीषि पृथगाश्रया अवबोद्धुं स्वभावेन नहि लक्षणमस्तितान् कर्म चैव हि सर्वेषां कारणानां प्रयोजनं श्रेयः पापीयसां छात्र फलं भवति कर्मणां निःश्रेयस फलामेव फलावेव धर्मार्था वितरावपि अधर्मानर्थयोः प्राप्तं फलं च प्रात्यवायिकम् ऐह लौकिकपारक्यं कर्म पुंभिर्निषेव्यते कर्माण्यपि तु कल्याणि लभते काममास्थितः तत्र क्लुप्तामिदं राज्ञा हृदि कार्यं मतं च नः शत्रौ हि साहसं यत्तद् कभिवात्रपनीयते एकस्यैवाभियाने तु हेतुर्यः प्राकृतस्तत्त्वया तत्राप्यनुपपन्नं ते वक्ष्यामि यदसाधु च येन पूर्वं जनस्थाने बहवोति बलास्तदा राक्षसा राघवं त्वस्था कथमेका जयिष्यसि ये पूर्वं निर्जितास्तेन जनस्थाने महोजसः राक्षसान् तान् पुरे सर्वान् भीतानद्य न पश्यसि तं सिंहमिव संक्रुद्धं रामं दशरथात्मजं सर्पं सुप्तमहो बुद्ध्वा प्रबोधयितुमिच्छसि ज्वलन्तं तेजसा नित्यं क्रोधेन च दुरासदं कस्तं मृत्युमिवासह्यां मासाधयितुमिच्छति संशयस्थमिदं सर्वं शत्रोः प्रतिसमासने एकस्य गमनं तात न हि मे रोचते भृशं हीनार्थस्तु समृद्धार्थं को रिपुं प्राकृतं यथा निश्चित जीवितत्यागे वशमानोतुमिच्छति यस्य नास्ति मनुष्येषु सदृशो राक्षसोत्तम कथमाशंससे योद्धुं तुल्येनेन्द्रविवस्वतोः एवमुक्त्वा तु संरब्धं कुम्भकर्णं महोदरः उवाच राक्षसां मध्ये रावणं लोकरावणम् लब्ध्वा पुरस्तात् वै देहीं किमर्थं त्वं विलम्बसे यदीच्छसि तदा सीता वशगाते भविष्यति दृष्टः कश्चिदुपायो मे सीतोपस्थानकारकः रुचितश्चेत् त्वया बुद्ध्या राक्षसेन्द्र ततः शृणु अहं द्विजिह्वसंवादि कुम्भकर्णो वितर्दनः पञ्चरामवधायैत निर्यान्तीत्यवघोषय ततो गत्वा वयं युद्धं दास्यामस्तस्य यत्नतः जेष्यामो यदि ते शत्रून् नोपायैः कार्यमस्ति नः अत जीवति न शत्रुर्वयं च कृतसंयुगाः ततः समाभिपत्स्यामो मनसा यत्स्यमीक्षितं वयं युद्धादिहैष्यामो रुधिरेण समुक्षिताः
विदार्य स्वतनुं बाणौ रामनामाङ्कितैश्वरैः भक्षिता राघवोऽस्माभिर् लक्ष्मणश्चेति वादिनः ततः पादौ ग्रहीष्यामस्वम् अस्त्वं न कामं प्रपूरय ततो घोषय पुरे राजस्कन्देन पार्थिव हतो रामः सह भ्रात्रा ससैन्य इति सर्वतः प्रीतो नाम ततो भूत्वा भृत्यानां त्वमरिन्दम भोगांश परिवारांश कामन् वसुच शादापय ततो माल्यानिवासांसि वीराणामनुलेपनं देयं च बहुयो देभ्यः स्वयं च मुदितः पिब ततोऽस्मिन् बहुलीभूते कौलीने सर्वतो गते भक्षित ससुहृद् रामो राक्षसैरिति विश्रुते प्रविश्याश्वास्य चापि त्वं सीतां रहसि सान्त्वयन् धनधान्यैश्च कामैश्च रत्नैश्चैनां प्रलोभय अनयोपधया राजन् भूय शोकानुबन्धय अकामा त्वद्वशं सीता नष्टनाथो नष्टनाथा गमिष्यति रमणीयं हि भर्तारं विनष्टमधिगम्य सा नैराश्यात् स्त्रीलगुप्तस्य गुप्त्वा च त्वद्वशं प्रतिपत्स्यते सा पुरा सुखसंवृद्धा सुखार्हा दुःखकर्षिता त्वय्यदीनं सुखं ज्ञात्वा सर्वथैव गमिष्यति एतत् सुनीतं मम दर्शनेन रामं हि दृष्ट्वैव भवेदनर्थः इहैव ते सेत्स्यति मोत्सुको भूर्महान् महान युद्धेन सुखस्य लाभः अनष्टसैन्यो ह्यणवाप्तसंशयो रिपुं त्वद्युद्धेन जय जनाधिप यशश्च पुण्यं च महान् महीपतिः श्रियं च कीर्तिं च चिरं समश्नुते इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चतुष्षष्टितमः सर्गः।